नमः सर्वेभ्यः। सर्वे जनाः सुखिनो भवन्तु, दीर्घायुष्मान् भव, स्त्रीभ्यः दीर्घसुमङ्गली भव, व्यापारजनैः कोटि कोटि लाभं सम्पाद्यं प्राप्तिरस्तु, सर्वमङ्गलानि अभिवृद्धिर्भवतु तथास्तु. So I am continuing संस्कृत भाषायां द्वितीय विभागम् अहम् अनुवर्तयामि. कथम् अस्माभिः मोदी महोदयाय आगमन निर्वाचन समये मतदानं दातव्यम् इति. Why should we vote for Shri Modi Mahodaya in the coming parliamentary elections? संस्कृत भाषायां विवक्ष्यामि. अतः अहं किं वदामि चेत् पूर्वभागे अहं स्पष्टतया उक्तवान् किमर्थम् अस्माभिः मोदी महोदयस्य कृते मतदानं दातव्यम् इति. तस्य गुणातिशयः, तस्य औषध उपचारं, विशेषतया कोविड काल क्रूर व्याधि काल समये सः दत्तवान्. अत्यन्तं सः ददानः एतादृश औषध औन्नत्य उपचारम् अत्यन्तं वरिष्ठमेव. तदर्थम् अस्माभिः इदानीन्तन वेलायां जीवनं कुर्वन्तः स्मः. अथवा बहवः जनाः मरणं प्राप्त्वा स्वर्गलोकं गतवन्तः अपि. परन्तु मोदी महोदयस्य हृदयपूर्व मानसिक यथार्थ औषध उपचारम् अस्माकं देशजनानाम् अत्यन्तं सौकर्येण सुखेन जीवनं करणीया इति एतत् चिन्तनं तस्य मनसि स्थापयित्वा, तस्य मनसि स्वयमेव अस्ति. स्थापितुम् आवश्यकं वा मार्गं वा आवश्यकं नास्ति. स्वयमेव तस्य शरीरे विद्यमानाः एतत् स्वभावम् एव अत्यन्तं वरिष्ठं. मम देशे मम जनाः, मम देशे मम विद्यमानाः मम जनाः सर्वमपि सुखेन निरामयेण जीवनं कर्तव्यम् इति एतत् चिन्तनं. तदर्थमेव प्रत्येकतया विशेषतया सः एतादृश औषध उपचारं कृत्य शुल्कं विना, वितौट् फीस्, शुल्कं विना सः कृतवान्, सः दानं कृतवान्. तदर्थं गुरुदक्षिणा एव अस्माभिः निर्वाचनं मुखेन एतत् आगमन समये मतदान मुखेन एतत् आगमन निर्वाचन काले निर्वाचन समये अस्माभिः मतदानं मोदी महोदय उद्दिश्य निर्बन्धेन कर्तव्यं. मतदानं तस्य कृते दातव्यम्. यदि वयं न कुर्मः चेत्, ददामः चेत्, तर्हि पापम् एव मिलति, शापम् अन्यः. यदि वयं गुरुदक्षिणा वयं न ददामः चेत् शापं स्वयमेव आगच्छति. गुरुशापम् इति अस्ति. मोदी महोदयः गुरुशापं न ददाति, वयं जानीमः. परन्तु देवताः, एतत् प्रपञ्चे विद्यमानाः देवताः, ते शापं कुर्वन्ति, शापं ते ददति. किं शापं? गुरुदक्षिणा सः त्वं न दत्तवान् इति अन्यरीत्या अपररीत्या अपरमार्गे ते शापं ददति. तत् शाप विमोचनार्थम् अथवा पाप विमोचनार्थं वयं पुनरपि मरणम् इति नीत्वा तद् नेतुम् आवश्यकम्. पुनरपि मरणं, पुनरपि जरणं स्वयमेव आगच्छति. ऑटोमेटिकली इट विल कम. कारणं सर्व पापानि सर्वमपि निरुध्य शुद्धरीत्या वयं स्वर्गलोकम् अस्माभिः गन्तव्यम् इति शास्त्रमस्ति. पापेन सह स्वर्गलोकं गन्तुं न सन्दर्भः मिलति, न गन्तुं शक्यते. अतः गुरुदक्षिणा यदि वयं न ददामः चेत् पापं शापं भवति. शापात् पापं भवति. पाप विमोचनार्थं पुनरपि मरणं, पुनरपि जरणम् इति वंशात् वंशं बहवः जन्मः अस्माभिः
नेतुं सन्दर्भः भवितव्यम् अतः तत् विमोचनार्थं तत् यदि वयं विरुद्ध्य तत् शापं विरुद्ध्य वयं स्वर्गलोकं गच्छामः चेत् गुरुदक्षिणा आवश्यकम् अतः एव गुरुदक्षिणा धनं धान्य मुखेन दातुम् आवश्यकं नास्ति मोडी महोदयस्य कृते धनमेव अस्ति धान्यमेव अस्ति पर्याप्तरीत्या अलं रीत्या धनमस्ति तत् पर्याप्तं मतदानमुखेन पुनः अपि तत् राजसिंहासन आसने तत् उपवेशितुम् आवश्यकमेव अस्माकं पुनः अस्माकं देशस्य प्रधानमन्त्री मोदी महोदयः एव भवितव्यम् आगन्तव्यम् इति निर्बन्धेन यदि वयं निश्चयं कुर्मः चेत् मोदी मतदानमुखेन वयं मोदी महोदयस्य कृते मतदानं दातव्यम् तस्य स्वभावं पश्यतु अस्माकं भारतदेशस्य संस्कृति अनुसृत्य क्षेत्राटनं सर्वक्षेत्रेषु गत्वा उदाहरणं केदारनाथ गत्वा तत्र पूजादिकं वा अथवा रामानुजाचार्य क्षेत्रं गत्वा तत्र पूजादिकं वा अथवा श्रीरङ्गम् अथवा अन्यच रामेश्वरं सर्वमपि शास्त्रम् अस्माकं देशे विद्यमानाः शास्त्रम् अनुसृत्य अनुष्ठादिकं सर्वमपि सम्पूर्णरीत्या स्वीकृत्य क्रमेण संस्कृति मुखेन कलाचार मुखेन शास्त्रं स्वीकृत्य शास्त्रम् अनुसृत्य सः सर्वकार्याणि क्षेत्रकार्याणि पवित्रकार्याणि मन्दिरस्य पूजादिकं कार्याणि सर्वमपि क्रमेण स्पष्टतया सः अकरोत् इति वयं जानीमः तत् कृत्य एव प्राणप्रतिष्ठम् अयोध्या महानगरे सः रामपिरानस्य प्राणप्रतिष्ठं सः कृतवान् सः अकरोत् तत् आवश्यकमेव अतः अहं किं वदामि दैविक भक्तिरीत्या अपि सः गच्छति राष्ट्रीयरीत्या अपि गच्छति राष्ट्रम् अनुसृत्य वित्तरीत्या वा वित्त फैनान्स रीत्या वा अस्माकं देशस्य वर्धनं हिमालय शिखर पर्वन्तम् अपि गतम् एधन्ते अस्माकं देशस्य वित्त रीत्या वर्धनं वा अथवा विज्ञान रीत्या वर्धनं वा भौतशास्त्रं रीत्या वर्धनं वा रसायनशास्त्रं रीत्या वर्धनं वा अन्यग्रहस्य विज्ञानं वा प्रक्षेपणं वा सैटेलाइट अग्नि सर्वमपि प्रक्षेपणं वा सर्वक्षेत्रेषु प्राधान्यस्थानं लभ्यते अस्माकं देशस्य स्थानं प्राधान्यमेव औन्नत्य उन्नतरीत्या अस्माकं देशम् अपि एधन्ते अस्माकं देशम् एधते तत् स्पष्टमेव तत् विषये आशंका सन्देहः किमपि नास्ति सर्वक्षेत्रेषु वित्त क्षेत्रेषु फाइनान्स मैटर्स वा उत्पादन क्षेत्रेषु प्रोडक्शन वा सेवा क्षेत्रेषु सर्विस ओरिएंटेड कंप्यूटर इति वा संगणक यंत्र विषये वा कंप्यूटर विषये वा अग्निस्फोटकं विषये वा प्रक्षेपणं विषये वा सैटेलाइट प्रक्षेपणं विषये वा सर्वक्षेत्रेषु अस्माकं देशं हिमालय शिखर पर्यन्तं मम अभिप्राय प्रकारः गत 10 वर्षे प्राप्तम् इति निश्चयेन अहं वदामि एतत् सर्वमपि अन्यः अपरः अहं किं वदामि यदि वयं गुरुदक्षिणा न दद्मः चेत् तर्हि पापं निश्चयेन भवति अन्य मत जनाः कृते अहं वदामि इस्लामीय मतं वा अथवा क्रिस्तव मतं वा
दैव भक्ति आवश्यकं, दैव चिंतन, दैवीक चिंतनम आवश्यकम् इति सर्व मतेषु रचितवन्तः अस्माकं प्राचीनकालः ऋषयः। वेदशास्त्रेषु अस्ति आकाशात् पतितं तोयं यदा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति इति। किमपि मार्गे त्वं वयं विश्वासं कुर्मः चेत् अन्तिमकाले अन्तिमसमये सर्वे भक्तिः, सर्वे देवता प्रार्थना, समुद्र सर्वे नदी समुद्र सागरं कृते ते गच्छति, मिलति, ऐक्यरीत्या मिलति। किमपि मार्गम् अस्ति चेत् अपि चिन्ता मास्तु। तादृशमेव भगवत् चिन्तना, भगवत् संस्कृतिः, भगवत् पूजादिकं वा भगवत् प्रार्थना वा। विधविधानि प्रार्थनाः सन्ति, परन्तु ते सर्वे अपि अन्तिमसमये ते केशवः प्रति गच्छति। केशवः इति भगवान् आत्मा, परमात्मा प्रति गच्छति इति शास्त्रमस्ति। अतः परन्तु दैव विश्वासं, दैविक भक्ति आवश्यकं। परन्तु ये नास्तिका जनानां कृते किमपि दैविक भक्ति नास्ति, दैवं नास्ति इति ते वदन्ति। अतः कुरान् मध्ये किमपि दण्डना तत्र अस्ति, दण्डना अस्ति, इस्लामीय जनाः ते जानन्ति। तादृशमेव यूद क्रिस्तु जनानां पुस्तकेषु सर्वमपि सन्ति। दैवचिन्तनम् आवश्यकं। दैवचिन्तनं नास्ति चेत् किमपि प्रयोजनं न, किमपि परिमाणं लाभं वा सन्तोषं वा न भवति। अस्माकं देशे कम्युनिस्ट् दलमस्ति, अथवा अन्य तमिळ्नाडु मध्ये किञ्चित् दलमस्ति। ते सर्वे अपि नास्तिकाः जनाः एव, नास्तिकाः राजपालकाः एव। तेषां कृते कथं अदृष्टं भवति, कथं राशिफलं भवति। दैवविश्वासः अस्ति चेत् राशिफलं भवति। अदृष्टम् आवश्यकं। किमपि वयं तीर्मानं, वयं निश्चयं वयं कुर्मः चेत् अदृष्टम् आवश्यकं हस्तस्य उपरि। नो चेत् किमपि प्रयत्नं वयं कुर्मः चेत् प्रमाणं वा लाभं वा सम्पादितुं न शक्यते। अतः एव यमधर्मराजा नचिकेतस्य कृते वदति, एष सर्वेषु भूतेषु गुडो आत्मा न प्रकाशते। सर्वेषां भूतेषु आत्मा सन्ति, ते न प्रकाशयति, आत्मा न प्रकाशयति। किञ्चित् शरीरे इतः अतः एकं शरीरे ते प्रदर्शयति अपि। तदर्थं किं सः वदति चेत्, राशिः अदृष्टम् अस्माकं पवित्र गुणादशयः, पापं विना अस्माकं जीवनं वयं कुर्मः चेत् सर्व राशिः, सर्व अदृष्टं लभ्यते इति स्पष्टतया यमधर्मराजा नचिकेतस्य कृते वदति। अतः मोडी महोदयस्य कृते सर्वमस्ति, किमपि अपवित्र कार्याणि न सन्ति, सर्वमपि पवित्रम् एव। मधुपानं न पिबति। मम पूर्वभागम् एव अहम् उक्तवान्, मधुपानं वा मांसाहारं वा धूम्रपानं, स्मोकिंग वा किमपि न करोति। पवित्र शुद्ध शरीरमेव, ज्ञानमेव, चिन्तनमेव तस्य कृते। सर्वेषां लोकानां प्रदेशानां वैदेशिकगदानां विद्यमानः अध्यक्षकः, राजपालकाः बहवः सन्ति। तेषां गुणादशयः भवन्तः सर्वे अपि परिशीलयन्तु। तेषां गुणादशयः करः अस्माकं प्रधानमन्त्री मोदी महोदयस्य अपेक्षया कथं ते कार्याणि कुर्वन्ति। मधुपानं वा अथवा मांसाहारं वा अथवा धूम्रपानं, सर्वकार्याणि अपवित्रकार्याणि ते कुर्वन्ति, दोषकार्याणि ते कुर्वन्ति, ते जानन्ति। परन्तु अस्माकं प्रधानमन्त्री, भवन्तः सर्वे, भवतः ज्ञानमस्ति न, सर्वे अपि भवतः सर्वे अपि ज्ञानमस्ति, जानन्ति, अहं जानामि। अतः सर्व राजपालकाः, वैदेशिकदेशानां विद्यमानाः सर्व राजपालकाः अपेक्षया अस्माकं देशस्य प्रधानमन्त्री मोदी महोदयस्य
स्वगुणं वा स्वकर्मं वा सर्व संस्कृतिः वा कार्याणि वा चिन्तनं वा सर्वमपि शुद्धमेव पवित्रमेव हिमालय शिखर पर्यन्तं पवित्रमेव इतोपि पवित्रं नास्ति इति अहं मन्ये अन्यथा अत्यन्तं पवित्र गुणादशयः सः प्रदर्शयति मोदी महोदय अतः कृपया सर्वेषु भवन्तः सर्वे कृपया मोदी महोदयस्य कृते मतदानं करोतु यदि वयं न कुर्मः चेत् तर्हि पापम् एव लभ्यते पापं वंशात् वंशं पापमेव लभ्यते गुरुदक्षिणा आवश्यकं कारणं सः एक प्राधान्यकार्यं वित्तकार्यं वा उत्पादनकार्यं वा तत् वा बौद्धशास्त्रकार्याणि वा सर्वमपि परित्यज्य अस्माकं जीवनस्य सुरक्षितं सः एव दत्तवान् कोविड काल समये अहं मम पूर्व विभागे अहं स्पष्टतया तत् विवरणं कृतवान् अतः कृपया सर्वेषु जनेषु मोदी महोदयस्य कृते मतदानं करोतु इस्लामीय जनाः वा अथवा क्रिस्तवः जनाः वा कृपया मोदी महोदयाय भवन्तः सर्वेपि मतदानं करोतु कारणं सः दैवभक्तिशालिनः एव भवतः कुरान् मध्ये वा बैबल् मध्ये वा ते किं वदन्ति आचार्याः किं वदन्ति दैवभक्ति आवश्यकं दण्डना अन्यच अपरः दण्डना अस्ति भवन्तः सर्वेषु शास्त्रेषु अपि अस्ति किं दण्डना इति अतः कृपया आस्तिक जनः एव अस्माकं प्रधानमन्त्री मोदी महोदयः तस्य कृते कृपया क्रिस्तवजनाः वा इस्लामीयजनाः वा हिन्दुजनाः वा सर्वे अपि कृपया मतदानम् एतत् आगमन निर्वाचन समये करोतु इति अहं प्रार्थयामि नो चेत् भवतः एव निश्चयं करोतु किं भवितव्यम् इति धन्यवादः आशिषः पुनर्मिलामः तावत्पर्यन्तं सर्वे जनाः सुखिनो भवन्तु धन्यवादः।